सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वंदे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वंदे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानं माहुतं मन्ये वंदे संस्कृतमातरं वंदे संस्कृतमातरं। सर्वेभ्यः नमस्कारः। इदानीं अध्ययनवर्गः दश, पुस्तकसंख्या अष्ट वयं पश्यामः। वृत्तेन हि भवत्यार्यो न धनेन न विद्यया। वृत्तेन हि भवत्यार्यो न धनेन न विद्यया। वृत्तेन हि भवति आर्यः न धनेन न विद्यया इति सूक्तिः अस्ति। वृत्तेन हि भवति आर्यः न धनेन न विद्यया। आर्यः भवति आर्यः इत्युक्ते पूजनीयः गौरवार्हः भवति। एकः गौरवार्हः भवति, गौरवं प्राप्तुं शक्तः भवति, युक्तः भवति। कदा एकः आर्यः पूजनीयः भवितुम् अर्हति इत्युक्ते वृत्तेन इत्युक्ते चारित्र्येण, उत्तमचारित्र्यम् अस्ति चेत् एकः पूजयितुम् अर्हः भवति। उत्तमचारित्र्यं भवति चेत् एकः पूजयितुम् अर्हः भवति। एवमेव पूजनीयः भवितव्यः चेत् चारित्र्यम् आवश्यकम्। तस्य किं न आवश्यकम्? धनं वा विद्या। धनं नास्ति चेदपि उत्तमचारित्र्यम् अस्ति चेत् सः पूजनीयः गौरवार्हः एव। एवमेव विद्याज्ञानं नास्ति एकस्य, परन्तु तस्य उत्तमचारित्र्ययुक्तवान् अस्ति, गुणयुक्तवान् अस्ति, सद्गुणाः सन्ति चेत् सः अपि पूजनीयः एव, पूजयितुम् अर्हः एव। अतः एकस्य गौरवस्य कारणं भवति चारित्र्यम्। केवलं विद्या वा धनं वा पूजयितुम् अर्हः न भवति। यदा विनयं भवति, यदा चारित्र्यं भवति, तदा एव विद्यायाः अपि गौरवं भवति, धनस्यापि तदा एव गौरवं भवति। केवलं धनं केवलं विद्या वा पूजनीयतां न प्राप्नोति। अतः एकस्य गौरवस्य कारणं भवति वृत्तं चारित्र्यमेव। विजयवैदेही भगिनी एकवारं पठतु। वृत्तेन हि भवत्यार्यो न धनेन न विद्यया। अर्थमपि विद्या वा धनं गौरवं न ददाति, चारित्र्यमेव एकस्य गौरवं ददाति। अस्तु, उपरि पश्यामः। इदानीं कृदन्तविषये वयं दृष्टवन्तः, बहून् विषयान् दृष्टवन्तः। अस्मिन् वर्गे वयं सतिसप्तमी एवमुक्ते भावलक्षणसप्तमी इति विषयमधिकृत्य वयं पश्यामः। सति सप्तमी, सप्तमी इत्युक्ते वयं जानीमः सप्तमी विभक्तिः इति, तदाधारेण कोऽपि विषयः अत्र उच्यते, तदेव सतिसप्तमी। तस्य अपरं नाम भावलक्षणसप्तमी इति भवति। कदा सतिसप्तमी भविष्यति इति वयं पश्यामः।
एकस्मिन् महावाक्ये प्रधानवाक्यस्य समयसूचनार्थम् अप्रधानवाक्यं भवति चेत् अप्रधानवाक्यस्य कर्ता कृदन्तम् कृदन्तम् इत्युक्ते क्रियापदम् च सप्तमी विभक्त्यां भवति। इदानीं वाक्यद्वयं मिलित्वा एकं बृहत् वाक्यं भवति, बृहत् वाक्यं भवति। तस्मिन् बृहति वाक्ये एकस्मिन् महावाक्ये प्रधानवाक्यस्य मुख्यवाक्यस्य समयसूचनार्थम् अप्रधानवाक्यम् अन्यत् भवति, तत्र अप्रधानवाक्यस्य कर्ता तस्य कृदन्तं क्रियापदं च सप्तमी विभक्त्यां भवति इति अर्थः। अध्यापके आगते सति छात्राः उत्तिष्ठन्ति इति एकं वाक्यं भवति। अध्यापके आगते सति छात्राः उत्तिष्ठन्ति, अत्र वाक्यद्वयं भवति। किम्? अध्यापकस्य आगमनम् इति एकं वाक्यं, छात्राणाम् उत्थानम् इति एकं वाक्यम्। एतद्वयमपि वाक्यं मिलित्वा अध्यापके आगते सति छात्राः उत्तिष्ठन्ति इति एकं बृहत् वाक्यं भवति। अत्र मुख्यं वाक्यं भवति छात्राः उत्तिष्ठन्ति, तदेव प्रधानं कार्यं भवति। छात्राणाम् उत्थानमेव प्रधानं कार्यम्, अतः छात्राः उत्तिष्ठन्ति इति वाक्यमेव प्रधानं भवति। छात्राणाम् उत्थानकार्यस्य समयं सूचयति। किं सूचयति? समयम्। अध्यापकस्य आगमनमेव छात्राणाम् उत्थानस्य समयं सूचयति। यदा अध्यापकः आगच्छति तदा छात्राः उत्तिष्ठन्ति इति भवति। अध्यापकस्य आगमनमेव छात्राणाम् उत्थानस्य समयं सूचयति, अतः अध्यापकस्य आगमनम् अप्रधानवाक्यं भवति, छात्राणाम् उत्थानमेव प्रधानवाक्यं भवति। अत्र अप्रधानवाक्यस्य कर्ता अध्यापकः, क्रियापदं कृदन्तं भवति आगमनम् इति, आगते आगत इति। एवम् अनयोः द्वयोः अपि अप्रधानवाक्यस्य कर्त्रोः क्रियापदस्य च सप्तमी विभक्ति भवति इति सतिसप्तमी भावलक्षणसप्तमी इत्यस्य नियमः भवति। अत्र अस्मिन् वाक्ये अप्रधानवाक्यं भवति अध्यापकस्य आगमनम्, अतः अत्र अध्यापक इति कर्त्रोः, अनन्तरम् आगमनम् इति क्रियापदस्य च सप्तमी विभक्ति भवति। अध्यापके आगते सति इति एतयोः योजनं करोति सति इति शब्दः। एवम् अध्यापके इति कर्तृपदस्य, आगत इति क्रियापदस्य च सप्तमी विभक्तिः भवति, अतः अध्यापके आगते सति छात्राः उत्तिष्ठन्ति इति प्रधानवाक्यं भवति। एवं यदा वाक्यद्वयं मिलित्वा एकं बृहत् कार्यं भवति, एकं बृहत् वाक्यं भवति, तत्र प्रधानवाक्यस्य कार्यस्य समयसूचनम् अप्रधानवाक्यं करोति चेत् तदा अप्रधानवाक्यस्य कर्तृपदस्य क्रियापदस्य च सप्तमी विभक्तिः भवति। अत्र उदाहरणम् अस्ति अध्यापके आगते सति छात्राः उत्तिष्ठन्ति। अत्र वाक्यद्वयं भवति अध्यापकस्य आगमनं, छात्राणाम् उत्थानम्। छात्राणाम् उत्थानमेव प्रधानकार्यं भवति, तस्य समयनिर्धारणं समयसूचनं करोति अध्यापकस्य आगमनम्, अतः अत्र अप्रधानवाक्यस्य अध्यापकस्य आगमनस्य कर्तृपदस्य अध्यापकस्य क्रियापदस्य आगत इत्यस्य च सप्तमी विभक्तिः भवति। अध्यापके आगते सति इति।
सूर्ये उदिते कमलानि विकसन्ति, अत्र प्रधानं भवति कमलानां विकसनं, तस्य समय सूचनं सूर्यस्य उदयः एव, अतः सूर्यस्य उदयस्य च सप्तमी विभक्तिः भवति सूर्ये उदिते। अस्तंगते सूर्ये पक्षिणः नीडं गच्छन्ति, पक्षिणां नीडागमनमेव प्रधान कार्यम्, अतः अप्रधान कार्यस्य सूर्य अस्तमयस्य कर्तृपदस्य सूर्यस्य क्रियापदस्य गमनस्य च सप्तमी विभक्ति भवति गते सूर्ये, अस्तंगते सूर्ये। एवमेव अन्यानि वाक्यानि अपि, चन्द्रे उदयति सति शीतलं भवति। विजयवैदेही भगिनी अत्र भवती वदतु, चन्द्रे उदयति सति शीतलं भवति, अत्र प्रधानवाक्यं किं भवति? शीतलं भवति। शीतलम् इति प्रधानकार्यं भवति, अप्रधानकार्यं किं भवति? चन्द्रः उदयति, तद् अप्रधानवाक्यम् अस्ति। अत्र कर्ता कः? अप्रधानवाक्यस्य कर्ता कः? चन्द्रः। चन्द्रः। क्रियापदं भवति उद्यति, उदयः, उदयति, उदयः, उदयते इति। अतः अत्र किं भवति, कस्य सप्तमी विभक्ति भवति? अप्रधानवाक्यस्य चन्द्रे सप्तमी भवति, अप्रधानवाक्यस्य सप्तमी भवति कर्तृपदस्य, कर्तृपदस्य क्रियापदस्य, कर्तृपदं किं भवति? चन्द्रः। अतः चन्द्रे इति अवगतं वा? द्वितीय अन्यद् वाक्यं पठतु, रैल्याने। रैल्याने गते सति रैल्स्थानकं निःशब्दं भवति। अत्र किं प्रधानवाक्यम्? रैल्स्थानं निःशब्दं भवति इति प्रधानवाक्यम् अस्ति। अप्रधानवाक्यम्? रैल्याने गते, रैल्यानगमनम् अप्रधानवाक्यं भवति। अतः कस्य कस्य सप्तमी विभक्तिः भवति? अप्रधानवाक्यस्य कर्तृपदं रैल्यानं, तस्य रैल्याने इति सप्तमी, अपि तु गमनम्, गमनं क्रियापदं भवति, अतः गते इति तस्य सप्तमी विभक्तिः भवति। अस्तु वा? एवं एवमेव अस्तु। बालिकासु नृत्यतीषु सत्सु सर्वाः महिलाः गीतवत्यः, अत्र गीतवत्यः इति प्रधानवाक्यम्, बालिकासु नृत्यतीषु इति अप्रधानवाक्यं भवति, अत्रापि कर्तृपदस्य क्रियापदस्य च सप्तमी विभक्तिः। कारयानेषु गच्छत्सु सत्सु जनाः दूरं गच्छन्ति। इदानीं सति इति पदस्य अभावे अपि तस्य अर्थ अवगमनं वाक्ये भवति। इदानीं बालिकासु नृत्यतीषु सर्वाः महिलाः गीतं गीतवत्यः, अत्र सत्सु इति पदं नास्ति चेदपि तस्य अर्थस्य अवगमनं भवति एव। பெண்கள் நடனமாடும் பொழுது, குழந்தைகள் நடனமாடும் பொழுது பெண்கள் பாடுகிறார்கள், பொழுது சதி இத்தியஸ்ய அர்த்தாவகமனம் அத்ர, சதி இதி பதஸ்ய அபாவே அப்பி அர்த்தாவகமனம் பவதி ஏவ. ராகுணா சந்திரே கிரஸ்யமானே சதி போஜனம் ந கரணீயம், ராகுணா चन्द्रे ग्रस्यमाने सति भोजनं न करणीयम्। कपिषु पश्यत्सु सत्सु हनुमान् समुद्रलङ्घनं कृतवान्, कपिषु पश्यत्सु सत्सु हनुमान् समुद्रलङ्घनं कृतवान्। विजय वैदेहि भगिनी अत्र प्रधानवाक्यं किं भवति? हरि ओम्। विजय विजयी भगिनी अस्तु, अत्र समुद्रलङ्घनमेव प्रधानकार्यं भवति,
तस्य समय सूचनं ददाति कपि दर्शनम् एवं तस्य अप्रधानवाक्यस्य कपि इति कर्तृपदस्य पश्यति इति क्रियापदस्य च सप्तमी विभक्तिः भवति कपिषु पश्यत्सु सत्सु इति गोषु दुह्यमानासु सः गतः इदानीं पश्यामः गोषु दुह्यमानासु सः गतः गोषु दुग्धासु सः गतः गोषु दोक्ष्यमाणासु सः गतः अत्र एकमेव वाक्यं भिन्न भिन्न प्रयोगे कृतम् अस्ति गोदोहनमेव कार्यं भवति अनन्तरं गोपालस्य गमनमेव कार्यं भवति गोपालस्य गमनमेव यः गोदोहनं करोति तस्य गमनमेव प्रधानं कार्यं भवति अप्रधानकार्यं भवति गोदोहनं प्रधानकार्यस्य गमनस्य समयसूचनं ददाति गोदोहनम् अत्र प्रधानवाक्यं पश्यामः गोषु दुह्यमानासु सः गतः एतत् वाक्यं वर्तमाने काले भवति यदा सः गोदोहनं कुर्वन् आसीत् सः गतः गोषु दुह्यमानासु करकपडुम्बुळुदु सः गतः द्वितीयवाक्यं सूचयति भूतकालं गोषु दुग्धासु सः गतः यदा गावां दोहनं कृतं तदा सः गतः इति द्वितीय दुग्धासु करकपट्टपुळुदु सः गतः तृतीयवाक्यं सूचयति भविष्यत्कालं गोषु दोक्ष्यमानास्तु सः गतः करन्दु कोण्डिरुक्कुम् पुळुदु எப்பொழுது கறந்து கொண்டிருக்கிறான் இருப்பானோ சகாகதஹ இதி வாக்கியத்ரயம் காலத்ரயம் சூசயதி தத்ர சர்வத்ராபி அப்ரதான வாக்கியஸ்ய கர்த்ருபதஸ்ய க்ரியாபதஸ்ய ச சப்தமி விபக்திஹ பவதி அத்ர வாக்கியத்ரயே அபி காரியத்ரயம் பவதி பிரதமம் காரியம் தோஹனம் த்விதீயம் கமனம் பவதி अत्र प्रथमकार्यं कृदन्ते भवति प्रथमवाक्यं कृदन्ते वर्तमानकाले द्वितीयं भूतकाले तृतीयं भविष्यत्काले च भवति एते कृदन्ताः सुबन्ताः भवन्ति कृदन्ताः इत्युक्ते गतः इति सुबन्ते भवति इति अर्थः तदर्थं कथं कृदन्ते भवति इति कम्पमाना कम्पमाना कम्पमानया इत्यादयः उदाहरणं भवति येषु क्रियापदेषु येषु वाक्येषु कृदन्तरूपाः ओ इति शब्दस्य विशेषणरूपेण भवन्ति एतयोः गोदोहन गोदोहन इति द्वयोः शब्दयोः मध्ये सति इति सप्तमी विभक्तिद्योतकम् एकं पदं भवति गोषु दोग्धासु इति भवति अत्र गो इति कर्तृपदस्य दोग्धासु इति क्रियापदस्य गो इति पदं विशेष्यं भवति दोग्धासु इति पदं विशेषणं भवति अतः द्वयमपि समानलिङ्गे वचने विभक्त्यां भवति अस्तु वा एतयोः मध्ये सप्तमी विभक्तिद्योतकम् एकं पदं सति भवति अयं शब्दः वाक्ये न चेदपि एतस्य अर्थद्योतनं भवत्येव सति इति पदं नास्ति चेदपि तस्य अर्थावगमनं भवति एव अयं शब्दः अपि नामशब्दः एव सति इति शब्दः अपि नामशब्दः एव अत्रापि लिङ्गवचनविभक्त्यादिषु विशेष्यपदम् अनुसरति एतदपि विशेष्यरूपेण एव भवति अयमपि सति शब्दः विशेष्यरूपेण एव भवति एवं सत् इति शब्दस्य सप्तमी विभक्तिरूपम्
लिङ्गत्रये अपि पश्यामः एतत् सत् शब्दस्य पुल्लिङ्गे सप्तमी विभक्तिरूपम् एकवचने द्विवचने बहुवचने च भवति. सत् इति शब्दः अपि विशेषणरूपेण एव आगच्छति. एवं सति सत् शब्दस्य सप्तमी विभक्त्यां पुल्लिङ्गे रूपाणि. पुनः एकवारं पठतु. सति सतोः सत्सु. इदानीं स्त्रीलिङ्गरूपम् सत्यां सत्योः सतीषु. स्त्रीलिङ्गे यथा वयं नद्यां नद्योः नदीषु वदामः किल, एवमेव सत्यां सत्योः सतीषु. बालिकायां गतायां सत्यां. बालिकायां गतायां सत्यां. अत्र बालिकायाम् इति कर्तृपदं भवति, गतायाम् इति क्रियापदं भवति, कृदन्तरूपं क्रियापदं भवति. द्वयोः योजनं करोति सत्यां. பெண்ணானவள் செல்கின்ற சென்ற பொழுது அப்படிங்கிற அர்த்தம். ஏவம் அத்திர சத்யாம் இதி பதஸ்ய அபாவே அபி தஸ்ய அர்த்த அவகமனம் பவதி. எதி அஸ்தி சதி இதி பதஸ்ய பிரயோகா கிரியதே ததா தத்ர பாலிகா இதி சப்தஸ்ய கர்த்ருபதஸ்ய கிம் லிங்கம் கா விபக்திஹி கிம் வசனம் பவதி ததேவ சத் சப்தஸ்யாபி लिङ्गं वचनं विभक्तिः भवति इति अर्थः. अत्र स्त्रीलिङ्गे सप्तमी विभक्तिरूपं भवति सत्यां सत्योः सतीषु इति. अग्रिमं पठतु भवती. सती सतोः सत्सु. अत्र पुल्लिङ्गवत् अत्रापि नपुंसकलिङ्गस्य सप्तमी विभक्तिरूपं भवति सति सतोः सत्सु. रैल्याने गते सति. रैल्याने गते सति. रैल्यानेषु गतेषु सत्सु. रैल्याने गते सति इति प्रथमा सप्तमी विभक्ति एकवचनं भवति. रैल्यानेषु गतेषु सत्सु इति सप्तमी विभक्ति बहुवचनं भवति. सत्शब्दः अपि विशेषणरूपेण विशेष्यपदस्य कर्तृपदस्य लिङ्गवचनविभक्तिम् अनुसरति इति अर्थः. इदानीम् उदाहरणं पठतु भगिनि भवती. रामे पठति सति. आं भगिनि. आम् माता. रामे पठति सति कृष्णः अपि पठितवान्. अत्र रामः इति एकवचनम्, अतः सति इति एकवचनरूपं भवति. अनन्तरं रामकृष्णयोः पठतोः सतोः गोविन्दः अपि पठितवान्. रामकृष्णयोः इति द्विवचनं भवति, अतः सतोः इति भवति पुल्लिङ्गरूपम्. रामकृष्णगोविन्देषु पठत्सु सत्सु अन्ये सर्वे कोलाहलं कृतवन्तः. अत्र सत्सु इति रामकृष्णगोविन्द इति कर्तृपदं बहुवचने भवति, अतः सत्सु इति पदमपि बहुवचने भवति. सीता गच्छति सति. माला अपि गतवती. अत्र श्रीलिङ्ग एकवचनम्. सीतामाला गच्छत्योः सत्योः विमला अपि गतवती. अत्र स्त्रीलिङ्ग द्विवचनं भवति. सीतामाला विमलासु गच्छतीषु सतीषु नन्दिनी अपि गतवती. एवम् अत्र सीता माला विमला इति बहुवचनं भवति, अतः सतीषु इति सत्सब्दस्यापि स्त्रीलिङ्ग बहुवचनं भवति. अग्रिमम् तावदेव. एवं वयं सत्शब्दस्य प्रयोगः कर्तृपद अप्रधानवाक्यस्य कर्तृपदस्य क्रियापदस्य च सप्तमी विभक्तिः भवति तदा सप्तशब्दस्य
सप्तमी विभक्ति प्रयोग भवति इति वयं दृष्टवन्तः। एकस्मिन् महति वाक्ये वाक्यद्वयं भवति, प्रधानं वाक्यम् एकम् अप्रधान वाक्यम् एकम् इति भवति। प्रधान वाक्यस्य कार्य निर्णयं समय निर्णयं करोति अप्रधान वाक्यं। तस्य अप्रधान वाक्यस्य कर्तृपदस्य क्रियापदस्य च सप्तमी विभक्तिः भवति, तयोः मध्ये तत्सद्य प्रयोगः भवति इति वयं दृष्टवन्तः। अग्रिमं पश्यामः। प्रहेलिका। अपूर्वोऽयं मायादृष्टः कान्तः कमललोचने, सोन्तरं यो विजानाति स विद्वान् नात्र संशयः। अपूर्वोऽयं मायादृष्टः कान्तः कमललोचने, सोन्तरं यो विजानाति स विद्वान् नात्र संशयः। पठतु भगिनि। अपूर्वोऽयं मया दृष्टः कान्तकमललोचने, शोन्तरं यो विजानाति स विद्वान् नात्र संशयः। अत्र सामान्य अर्थापेक्षया विशेषः अर्थः अपि अस्ति अस्य श्लोकस्य। अत्र सामान्य अर्थः किं भवति? हे कमललोचने, अहं सुन्दरं नूतनं च एकं पदं दृष्टवती, तस्य मध्ये सो इति अस्ति, अस्य अर्थं ये जानन्ति ते निश्चयेन बुद्धिमान् एव इति सामान्य अर्थः। कः अर्थः? हे कमललोचने, अहं सुन्दरं नूतनं च एकं पदं दृष्टवती, तस्य मध्ये सो इति अस्ति, अस्य अर्थं यो ये जानन्ति ते निश्चयेन बुद्धिमान् एव इति अस्य श्लोकस्य सामान्यः अर्थः। विशेषः अर्थः अपूर्वः, अ इति अक्षरपूर्वः, अ इति अक्षरं पूर्वं भवति। कान्तः, क अन्तः, क इति अक्षरम् अन्ते भवति। सोन्तरम्, अन्तरम् इत्युक्ते मध्ये इति अर्थः। सोन्तरम् आ इति अक्षरस्य, क इति अक्षरस्य च मध्ये अन्तरम् मध्ये सो इति भवति। तदा आ सो क इति पदम् आगच्छति। तत् किं? तदेव अशोक। अशोक इत्युक्ते एकस्य वृक्षस्य नाम। सः एव विशेषः अर्थः। कथं जानीमः? अपूर्वः, आवै मुन्नारुडयदे, अपूर्वः, अकारः पूर्वं भवति। कान्तः, क अन्तः, क इति अक्षरम् अन्तिमं भवति। सोन्तरं, सः इति अक्षरम् अन्तरं भवति, मध्ये भवति। तत्पदं किम्? अ क मध्ये सो अशोक। अशोक इत्युक्ते एकस्य वृक्षस्य नाम। अवगतं वा भगिनी? विशेषार्थम् एकवारं पठतु। अपूर्वः अ इत्यक्षरपूर्वः, कान्तः क इत्यक्षरम् अन्ते भवति, शोन्तरं शो इति अक्षरं मध्ये भवति। तत् किम्? अशोक, अशोक एकस्य वृक्षस्य नाम। पुनः एकवारं श्लोकं पठतु। अपूर्वोऽयं मया दृष्ट कान्तकमललोचने, शोन्तरं यो विजानाति स विद्वान्नात्र संशयः। धन्यवादः भगिनि। उपरि पश्यामः। इदानीं सन्धिविषयः। वयं विसर्गसन्धिं पश्यन्तः स्मः। अत्र विसर्गसन्धि, विसर्गस्य सकारः भवति। पूर्वं वयं विसर्गस्य उकारः भवति, विसर्गस्य लोपः भवति, विसर्गस्य रेपः भवति इत्यादि दृष्टवन्तः। इदानीं विसर्गस्य सकारः भवति इति इमं विषयं पश्यामः। कदा विसर्गस्य सः भवति इति पश्यामः चेत्, यदा विसर्गः भवति विसर्ग अनन्तरं स त ठ इति अक्षराणि भवन्ति। सकारः,
तकारः ठकारः इति एतानि अक्षराणि सन्ति तदा विसर्गस्य स्थाने इस् भवति दन्तं दन्त्यं भवति सकारः इत्युक्ते ऋतुलसानां दन्ताः इति सकारः भवति सरस्वती इत्यत्र आगच्छति किल सः सकारः भवति अनन्तरं यदा विसर्गः विसर्गादनन्तरं शकारः चकारः छकारः इति एतानि अक्षराणि सन्ति तदा विसर्गस्य स्थाने इश् भवति इश् भवति एवं विसर्गः भवति विसर्गात् अनन्तरं षकारः टकारः ठकारः अस्ति चेत् तदा विसर्गस्य स्थाने इश् भवति यदा विसर्गः भवति विसर्गानन्तरं स त ठ इति एतानि अक्षराणि सन्ति चेत् तदा विसर्गस्य स्थाने इस् भवति विसर्गानन्तरं श च छ इति सन्ति चेत् तदा विसर्गस्य स्थाने इश् भवति विसर्गः अनन्तरं श ट ठ इति अक्षराणि सन्ति चेत् तदा विसर्गस्य स्थाने इश् भवति इदानीम् उदाहरणं पश्यामः कपिः सः अत्र विसर्गः भवति कपिः इति अनन्तरं सकारः भवति तदा विसर्गस्य स्थाने इस् भवति अन्तिमं रूपं भवति कपिः सः रामः तत्र अत्र विसर्गः भवति अनन्तरं तकारः भवति अतः विसर्गस्य स्थाने इस् भवति रामस्तत्र तृतीयम् उदाहरणं पीतः शङ्खः विसर्गः अनन्तरं शकारः भवति तदा विसर्गस्य स्थाने इश् भवति पीतशङ्खः शुभ्रः चन्द्रः अत्र विसर्गानन्तरं चकारः भवति यदि चकारः वा शकारः वा चकारः वा भवति तदा विसर्गस्य स्थाने इश् आगच्छति अतः शुभ्रश्चन्द्रः सेवकः छत्रं विसर्गस्य स्थाने इश् भवति सेवकश्छत्रम् इदानीं शिवः षण्मुखं विसर्गानन्तरं षकारः भवति अतः विसर्गस्य स्थाने इष् आगच्छति शिवषण्मुखम् विमर्शकः टीकते विसर्गानन्तरं ट भवति अतः विमर्शकस्टीकते इति भवति अवगतं वा विसर्गः विसर्गानन्तरं सकारः तकारः ठकारः अस्ति चेत् विसर्गस्य स्थाने सकारः भवति विसर्गानन्तरं शकारः चकारः छकारः अस्ति चेत् विसर्गस्य स्थाने इश् आगच्छति विसर्गानन्तरं शकारः चकारः ठकारः अस्ति चेत् विसर्गस्य स्थाने इश् आगच्छति सर्पिषितमं सर्पिष्टमम् इति एवं भवति अस्तु वा इदानीम् अन्वयरचनाक्रमं पश्यामः एतावत्पर्यन्तं विदुरः स्ववाक्यम् उक्तवान् आसीत् उपदेशं कृतवान् आसीत् तत्सर्वं श्रुत्वा धृतराष्ट्रः वक्तुम् आरभते सः आरम्भं करोति धृतराष्ट्रः पापाशङ्घी पापमेवानुपश्यन् पृच्छामि त्वां व्याकुलेनात्मनाहम् कवे तन्मे ब्रूहि तत्त्वं यथावत् मनीषितं सर्वमजातशत्रोः पापाशङ्घी पापमेवानुपश्यन्
पृच्छामि त्वां व्याकुलेन आत्मनाहम् कवे तन्मे ब्रूहि तत्त्वं यथावत् मनीषितं सर्वम् अजात शत्रोः इति धृतराष्ट्रः वक्तुम् आरम्भं करोति। पापाशंकी पापमेवानुपश्यन् पृच्छामि त्वां व्याकुलेन आत्मनाहम् कवे तन्मे ब्रूहि तत्त्वं यथावत् मनीषितं सर्वम् अजात शत्रोः। अस्तु माता। पापाशंकी पापमेवानुपश्यन् पृच्छामि त्वां व्याकुलेनात्मनाहम् कवे तन्मे ब्रूहि तत्त्वं यतावत् मनीषितं सर्वम् अजात्र शत्रोः। अस्तु धन्यवादः। इदानीं पदविभागं पश्यामः। पापाशंकी पापं एव अनुपश्यन् पृच्छामि त्वां व्याकुलेन आत्मना अहम् कवे तत् मे ब्रूहि तत्त्वं यथावत् मनीषितं सर्वं अजातशत्रोः। पापाशंकी पापं एव अनुपश्यन् पृच्छामि त्वां व्याकुलेन आत्मना अहम् कवे तत् मे ब्रूहि तत्त्वं यथावत् मनीषितं सर्वं अजातशत्रोः। इदानीम् अन्वयक्रमं पश्यामः। पृच्छामि पृच्छामि कः पृच्छति? अहं पृच्छामि। कः? अहं पृच्छामि। कीदृशः अहम्? पापाशंकी अहम्, पापसन्देहः एव भवति, तादृशी अहम्, पापाशंकी अहम्। पुनः कीदृशः? अनुपश्यन्, अनुपश्यन्। किम् अनुपश्यन्? पापम् अनुपश्यन्। एवं पापाशंकी अहम् पापमेव पश्यन् अस्मि, तादृशः अहम् इति धृतराष्ट्रः विदुरं वदति। पृच्छामि कः? अहं पृच्छामि। अहं पृच्छामि इति धृतराष्ट्रः वदति। कीदृशः अहम्? पापाशंकी अहम्। पुनः कीदृशः? अनुपश्यन्, अनुपश्यन् इत्युक्ते पश्यन् पार्तुकोण्डु। किम् अनुपश्यन्? पापम् अनुपश्यन्। पृच्छामि कं पृच्छामि? त्वां पृच्छामि। कं पृच्छामि? त्वां पृच्छामि। केन पृच्छामि? आत्मना पृच्छामि, मम आत्मना पृच्छामि। कीदृशेन आत्मना पृच्छामि? व्याकुलेन आत्मना पृच्छामि। भ्रमः अस्ति मम मनसि, भ्रमः अस्ति, तादृशेन व्याकुलेन आत्मना अहं पृच्छामि। कवे, हे कवे, ब्रूहि, भवान् वदतु, ब्रूहि। कः? त्वं ब्रूहि। कः? त्वं ब्रूहि इति धृतराष्ट्रः विदुरं वदति। किं ब्रूहि? तत्त्वं ब्रूहि। भवान् किं वदतु? भवान् तत्त्वं वदतु। कथं ब्रूहि? यथावत् ब्रूहि। यदस्ति तदेव ब्रूहि, अन्यथा न वक्तव्यम्। यथावत् ब्रूहि, यथावत् वदतु। पुनः किं ब्रूहि? मनीषितं ब्रूहि। यदिष्टं तद् ब्रूहि। कीदृशं मनीषितम्? सर्वं मनीषितं, यद् उत्तमं मनीषितं, मनसा इष्टं भवति तद् ब्रूहि। कस्य मनीषितम्? अजातशत्रोः, अजातशत्रोः
निशितं ब्रूहि। अतः इदानीम् अन्वयं पश्यामः। कवे पापाशंकी अहम् पापमेव अनुपश्यन् अस्मि। अहम् कथमस्मि? पापाशंकी अस्मि। अतः अहम् किं पश्यामि? सर्वदा पापमेव पश्यन् अस्मि। मम आत्मा कथमस्ति? व्याकुलं भवति। अतः व्याकुलेन आत्मना अहम् त्वाम् पृच्छामि। त्वम् अजातशत्रोः सर्वम् अनीशितम् तत्त्वम् यथावत् ब्रूहि इति अर्थः। तात्पर्यम् दोषः आगच्छति इति चिन्तनेन अहम् सर्वदा दोषमेव पश्यामि। मम मनसि शान्तिः नास्ति। अत एव अहम् त्वाम् पृच्छामि, भवान् वदतु। युधिष्ठिरः अजातशत्रुः माम् किम् चिन्तयति, माम् प्रति किम् चिन्तयति इति धृतराष्ट्रः विदुरम् वदति। मम मनसि भ्रमः अस्ति, अहम् शान्तियुक्तः नास्मि। मम मनसि शान्तिः नास्ति, अहम् व्याकुलः अस्मि। अतः भवान् कृपया माम् वदतु। सः अजातशत्रुः युधिष्ठिरः माम् किम् चिन्तयति इति भवान् वदतु इति धृतराष्ट्रः मृदुरम् पृच्छति। अवगतम् वा? इदानीम् पुनः एकवारम् पश्यामः। पृच्छामि कः अहम्? कीदृशः अहम्? पापाशङ्की। पुनः कीदृशः? अनुपश्यन्। किम् अनुपश्यन्? पापम् अनुपश्यन्। कम् पृच्छामि? त्वाम् पृच्छामि। केन पृच्छामि? आत्मना पृच्छामि। कीदृशेन आत्मना? व्याकुलेन आत्मना। कवे ब्रूहि। कः ब्रूहि? त्वम् ब्रूहि। किम् ब्रूहि? तत्त्वम् ब्रूहि। कथम् ब्रूहि? यथावत् ब्रूहि। पुनः किम् ब्रूहि? मनीषितम् ब्रूहि। कीदृशम् मनीषितम्? सर्वम् मनीषितम्। कस्य मनीषितम्? अजातशत्रोः मनीषितम्। कवे पापाशङ्की अहम् पापमेव अनुपश्यन् अस्मि। व्याकुलेन आत्मना त्वाम् पृच्छामि। त्वम् अजातशत्रोः सर्वम् अनीषितम् तत्त्वम् यथावत् ब्रूहि इति अन्वयः। तात्पर्यमस्ति दोषः आगच्छति इति चिन्तनेन अहम् सर्वदा दोषमेव पश्यामि। मम मनसि शान्तिः नास्ति। अत एव अहम् त्वाम् पृच्छामि, भवान् वदतु। युधिष्ठिरः माम् किम् चिन्तयति इति वदतु इति धृतराष्ट्रः विदुरम् पृच्छति। अग्रिमम् पश्यामः। चक्षुषा मनसा वाचा कर्मणा च चतुर्विधम् प्रसादयति लोकम्यः तम् लोकोऽनुप्रसीदति। चक्षुषा मनसा वाचा कर्मणा च चतुर्विधम् प्रसादयति लोकम्यः तम् लोकोऽनुप्रसीदति। भगिनी पठतु। अस्तु मातः। चक्षुषा मनसा वाचा कर्मणा च चतुर्विधम् प्रसादयति लोकम् यः तम् लोकोऽननुप्रसीदति। पुनः एकवारम् पठतु। चक्षुषा मनसा वाचा कर्मणा च चतुर्विधम् प्रसादयति लोकम् यः तम् लोकोऽनुप्रसीदति। धन्यवादः। इदानीम् पदविभागः। चक्षुषा मनसा वाचा कर्मणा च चतुर्विधम् प्रसादयति लोकम् यः तम् लोकः अनुप्रसीदति। सुलभमेव अस्ति। एकस्मिन्नेव स्थाने सन्धिपदम् भवति, तत्र पृथक् करणीयम्। लोकः अनुप्रसीदति इति, अन्यत् सर्वं पृथक् पदमेव अस्ति।
इदानीम् अन्वयरचनाक्रमं पश्यामः। अनुप्रसीदति, कः अनुप्रसीदति? लोकः अनुप्रसीदति, लोकः अनुप्रसीदति। कम् अनुप्रसीदति? तम् अनुप्रसीदति। तम् कीदृशं? तम् यः प्रसादयति, यः प्रसादयति महिच्चु पडुतिग्रानो, तम् अनुप्रसीदति प्रसादयति, तम् अवने अनुप्रसीदति। कम् प्रसादयति? लोकं प्रसादयति, लोकं प्रसादयति। कथं प्रसीदति? चतुर्विधं प्रसीदति। केन चतुर्विधं? चक्षुषा, मनसा, वाचा, कर्मणा। अन्वयः अस्ति यः चक्षुषा, मनसा, वाचा, कर्मणा च चतुर्विधं लोकं प्रसादयति, तं लोकः अनुप्रसीदति। मनसा, वाचा, कर्मणा, दर्शनेन च यः इति चतुर्विधेन यः लोकं प्रसादयति, तं लोकः अपि अनुप्रसादति, अनुप्रसीदति इति अर्थः। यः चक्षुषा, मनसा, वाचा, कर्मणा इति चतुर्विधेन लोकं प्रसादयति, तं लोकः अपि अनुप्रसीदति इति अर्थः। यः दर्शनेन, चिन्तनेन, वचनेन, कर्मणा इति चतुर्विधेन लोकं सन्तोषयति, तं लोकः अपि सन्तोषयति इति अर्थः। अवगतं वा? अग्रिमं पश्यामः। सङ्ग्राह्यविषयः अस्ति, अहल्या द्रौपदी सीता तारा मण्डोदरी तथा पञ्चकन्या स्मरेन्नित्यं महापातकनाशनम्। अहल्या द्रौपदी सीता तारा मण्डोदरी तथा पञ्चकन्या स्मरेन्नित्यं महापातकनाशनम्। एताः पञ्चकन्याः वयं प्रतिदिनं स्मरामः चेत् अस्माभिः कृतं सर्वं पापं गच्छति इति अर्थः। अतः प्रतिदिनं वयं पापं कुर्मः, एताः स्मरामः इति नास्ति। अज्ञात्वा कथमपि पापं कृतं चेत् तस्य परिहारः भवति एतासां स्मरणेन इति अर्थः। सर्वदा पापं कृत्वा कृत्वा एताः स्मरामः इति चिन्तनं नास्ति। अहल्या, ताः स्त्रियः काः? अहल्या, द्रौपदी, सीता, तारा, मण्डोदरी इति एताः पञ्चकन्याः वयं प्रतिदिनं स्मरामः चेत् अस्माभिः अज्ञात्वा, ज्ञात्वा वा कृतं पापं सर्वं नश्यति इति अर्थः। अहल्या, द्रौपदी, सीता, तारा, मण्डोदरी तथा पञ्चकन्या स्मरेन्नित्यं महापातकनाशनम्। विजयवैदेही भगिनी पठतु। अस्तु माता। अहल्या, द्रौपदी, सीता, तारा, मण्डोदरी तथा पञ्चकन्या स्मरेन्नित्यं महापातकनाशनम्। अहल्या, द्रौपदी, सीता, तारा, मण्डोदरी तथा पञ्चकन्या स्मरेन्नित्यं महापातकनाशनम्। तात्पर्यं, यः अहल्या, द्रौपदी, सीता, तारा, मण्डोदरी इति पञ्चकन्याः प्रतिदिनं स्मरति सः महापातकतः मुक्तः भवति। अग्रिमं पश्यामः। मत्स्य कूर्मो वराहश्च नरसिंहोऽथ वामनः, रामो रामश्च कृष्णश्च बुद्धः कल्किर्नमोऽस्तु ते,
मत्स्य कूर्मो वराहश्च नरसिंहोऽथ वामनः रामो रामश्च कृष्णश्च बुद्धः कल्किर्नमोऽस्तु ते। भगवान् विष्णुः दश अवतारान् स्वीकृतवान् इति वयं ज्ञातवन्तः। तान् अवतारान् स्मृत्वा वयं भगवन्तं नमस्कुर्मः इति अस्य श्लोकस्य तात्पर्यम्। अवताराः के इति मत्स्यः मीनः वयं जानीमः, कूर्म मत्स्यः कूर्मः वराहः नरसिंहः वामनः अनन्तरं रामो रामस्य इति पदद्वयम् अस्ति। प्रथमं रामः परशुरामः, द्वितीयरामः श्रीरामः। परशुरामः श्रीरामः कृष्णः बुद्धः कल्किः एतेषां नमस्कारः इति अर्थः। वयम् अन्यत् पाठमपि जानीमः, मत्स्य कूर्मो वराहश्च नरसिंहोऽथ वामनः रामो रामश्च कृष्णश्च। नरसिंह वामन भार्गव परशुराम राम बलराम कृष्ण इति वयं पठितवन्तः। वयम् इदानीं कुलु समये स्थापयामः, बलराम कृष्ण इति वयं स्थापयामः। परन्तु अत्र बुद्धः कल्किर्नमोऽस्तुते इति बुद्धः बुद्धप्रयोगमपि अत्र इति एकः पाठभेदः अपि अस्ति। एवं मत्स्य कूर्मो वराहश्च नरसिंहोऽथ वामनः रामो रामश्च कृष्णश्च बुद्धः कल्किर्नमोऽस्तुते इति एतान् वयं मनसि स्थापयित्वा भगवन्तं नमस्कुर्मः चेत् उत्तमः भविष्यति इति चिन्तनम्। भगिनी पठतु भगिनी। अस्तु माता। मत्स्य कूर्मो वराहश्च नरसिंहोऽथ वामनः रामो रामश्च कृष्णश्च बुद्धः कल्किर्नमोऽस्तु ते। मत्स्य कूर्मो वराहश्च नरसिंहोऽथ वामनः रामो रामश्च कृष्णश्च बुद्धः कल्किर्नमोऽस्तु ते। मत्स्य कूर्म वराह नरसिंह वामन परशुराम श्रीराम कृष्ण बुद्ध कल्कि इत्यादि दशावतारान् कृतवते भगवते विष्णवे नमः। अस्तु, धन्यवादः भगिनि। धन्यवादः माता। इदानीं सुभाषितं पश्यामः। आयुर्वर्षशतं नृणां परिमितं रात्रौ तदर्धं गतम् तस्यार्धस्य परस्य चार्धमपरम् बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितम् सेवादिभिर्नीयते जीवे वारितरङ्गचञ्चलतरे सौख्यम् कुतः प्राणिना। आयुर्वर्षशतं नृणाम् परिमितम् रात्रौ तदर्धम् गतम् तस्यार्धस्य परस्य चार्धमपरम् बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितम् सेवादिभिर्नीयते जीवे वारितरङ्गचञ्चलतरे सौख्यम् कुतः प्राणिनाम्। प्राणिनाम् कुतः सौख्यम्, प्राणिनाम् सौख्यम् कुत्र भवति इति प्रश्नः। कुत्र? जीवे, जीवने सुखस्य अवसरः कुत्र अस्ति? कस्मिन् जीवने, कीदृशे जीवने सुखस्य अवसरः कुत्र भवति इति प्रश्नः भवति। वारितरङ्गचञ्चलतरे जीवने, वारितरङ्गचञ्चलतरे जीवने यथा जले चञ्चलतरङ्गः भवति, तरङ्गः एकस्मिन् स्थाने न तिष्ठति, एवमेवं चञ्चलमेव भवति, एवमेव जीवनमपि चञ्चलं भवति, चञ्चलयुक्तमेव भवति, स्थिरं न भवति, उपरि गच्छति पुनः मध्य अधः आगच्छति, सुखं भवति दुःखम् आगच्छति, सन्तोषः भवति दुःखम् आगच्छति, एवमेवं परिवर्तनं भवति एव। एतस्मिन् जीवने कथं दुःखं, दुःखस्य अवसरः कुत्र भवति? जीवनस्य विशेषम् इतोपि वदति तत्र कति वर्षं
नियमितं भवति जीवनं आयुः वर्षशतम् इति पूर्वतनकाले शतवर्षम् इति निश्चितम् एवं शतं वर्षम् इति एकस्य मनुष्यस्य जीवनं नियमितं भवति तत्र अर्धभागः रात्रौ गतम् अर्धभागः इत्युक्ते पञ्चाशत् वर्षं यावत् रात्रौ गतम् अवशिष्टं भवति पञ्चाशत् वर्षम् तस्य अर्धस्य परस्य तस्य परस्य अर्धस्य इत्युक्ते पञ्चाशत् वर्षं गतम् अवशिष्टे पञ्चाशत् वर्षे अर्धम् अपरम् अपरम् अर्धम् इत्युक्ते पञ्चविंशति वर्षाणि अवशिष्टे पञ्चाशति वर्षे अर्धम् इत्युक्ते पञ्चविंशति वर्षं बालत्ववृद्धत्वयोः बाले वृद्धे च गच्छति पञ्चविंशति वर्षाणि बालत्ववृद्धत्वयोः गच्छति अनन्तरम् अवशिष्टमस्ति पञ्चविंशति वर्षाणि शेषं पञ्चविंशति वर्षाणि कथं गच्छति व्याधि वियोग वियोग इत्युक्ते पिरिव् दुःखसहितं सेवाकरणम् इत्यादिभिः कर्मभिः गच्छति पञ्चविंशति वर्षाणि पूर्वभागः बालः इति कारणेन गच्छति अन्तिमभागः वृद्धः इति कारणेन गच्छति पञ्चाशत् वर्षाणि यावत् निद्रायां गच्छति अवशिष्टपञ्चविंशतिभागे किं किम् आगच्छति वयं चिन्तयामः सुखमिति परन्तु तत्रापि किं किम् आगच्छति व्याधि इति एककारणं भवति वियोगः पिरिव् एवं तत्र दुःखम् आगच्छति अन्यत् किमपि नष्टं भवति दुःखं भवति किमपि किमपि दुःखम् आगच्छति एकनिमेषं सन्तोषम् अनुभवामः दशनिमेषं दुःखम् आगच्छति एवं परिवर्तनं भवत्येव एतादृशे जीवने सुखस्य अवसरः कुत्र अस्ति परन्तु जीवनं सुखमयम् इति वयं चिन्तयन् तदर्थं प्रयत्नं कुर्वन्तः स्मः इति वदति आयुर्वर्षशतं नृणां परिमितं रात्रौ तदर्धं गतं तस्यार्धस्य परस्य चार्धमपरं बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितं सेवादिभिर्नीयते जीवे वारितरङ्गचञ्चलतरे सौख्यं कुतः प्राणिना इति पृच्छति भगिनी एकवारं पठतु अस्तु माता आयुर्वर्षशतं नृणां परिमितं रात्रौ तदर्धं गतं तस्यादस्य परस्य चार्धमपरं बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितं सेवादिभिर्नीयते जीवे वारितरङ्गचञ्चलतरे सौख्यं कुतः प्राणिनाम् पुनः एकवारम् एतत् सर्वं कण्ठस्थीकरणम् इति उक्तमस्ति आयुर्वर्षशतं नृणां परिमितं रात्रौ तदर्थं गतं तस्यादर्श्य परस्य चार्धमपरं बालत्ववृद्धत्वयोः शेषं व्याधिवियोगदुःखसहितं सेवादिभिर्नीयते जीवे वारितरङ्गचञ्चलतरे सौख्यं कुतः प्राणिनाम् उत्तमम् मनुष्य अर्थमपि पठतु भगिनि अस्तु माता मनुष्याणां जीवनं शतवर्षम् इति निश्चितं भवति तत्र अर्धभागः निद्रायाम् अविष्टे अर्धे अवशिष्टे अर्धे अर्धभागः शैशवे वार्धक्ये च गच्छति अवशिष्टः भागः अन्येषां सेवायां व्याधिवियोगदुःखैश्च गच्छति एवं जीवनं चञ्चलतरङ्गाकुलं जलमिव अस्थिरं भवति एवं स्थिते सति मनुष्यस्य सन्तोषस्य अवसरः कुत्र अस्ति धन्यवादः धन्यवादः माता अग्रिमं श्लोकम् फलमलमशनाय स्वादुपानाय तोयं क्षितिरपि शयनार्थं वाससे वल्कलं च
नवधन मधुपान भ्रांत सर्वेन्द्रियाणाम अविनयम अनुमंतुम नोत्सके दुर्जनानाम फलमलम अशनाय स्वादुपानाय तोयम चितिरपि शयनार्थम वाससे वल्कलम च नवधन मधुपान भ्रांत सर्वेन्द्रियाणाम अविनयम अनुमंतुम नोत्सके दुर्जनानाम अत्र पद विभागं पश्यामः फलम अलम अशनाय स्वादु पानाय तोयम् क्षितिः अपि शयनार्थम् वाससे वल्कलम् च नवधन मधुपान भ्रांत सर्वेन्द्रियाणाम् एकपदं भवति नवधन मधुपान भ्रांत सर्वेन्द्रियाणाम् अविनयम् अनुमन्तुम् न उत्सहे दुर्जनानाम् अत्र किं वदति एकः उत्तमः वदति एवं किं वदति अशनाय फलम् अलम् अशनाय इत्युक्ते भोजनाय भोजननिमित्तं जीवनं कर्तुं भोजनम् आवश्यकं तदर्थं फलम् अलम् फलं पर्याप्तं फलं खादित्वा जलं पीत्वा वयं जीवनं कर्तुं शक्नुमः पूर्वतनकाले ज्येष्ठाः एवमेव बहुवर्षं यावत् जीवितवन्तः एवं फलम् अशनाय अलम् अनन्तरं स्वादुपानाय तोयं पर्याप्तं तोयम् इत्युक्ते उदकं जलं तोयम् इत्युक्ते जलं पर्याप्तं पानाय काफि वा चायं वा बूस्ट् वा अन्यत् किमपि न आवश्यकम् तोयम् उत्तम तोयं पर्याप्तम् उत्तम जलं पर्याप्तम् शयनार्थं निद्रां कर्तुं क्षितिः अपि पर्याप्तम् क्षितिः भूमिः भूमिः अपि पर्याप्तम् भूमौ अपि शय्यां कर्तुं शक्नुमः वाससे वल्कलं च वस्त्रनिमित्तं वाससे वासः वाससि वासांसि वाससे इति चतुर्थी विभक्तिः वाससे वल्कलं पर्याप्तं वल्कलम् इत्युक्ते वृक्षस्य त्वक् मरौरि पर्याप्तं नवद एवं स्थिते सति नवदन मधुपान भ्रांत सर्वेन्द्रियाणां केचन कथं सन्ति इदानीं नूतनतया अधिकधनम् आगतमस्ति ते किं कुर्वन्ति उपरि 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 नूतन नूतन वस्त्राणि वस्तूनि स्वीकुर्वन्ति अटनं कुर्वन्ति भोजनादिकम् आडम्बरेण कुर्वन्ति एवम् अनन्तरं ते मधुपान इव भ्रान्ताः सन्ति मधुपान कृतवान् कथमस्ति किं करोमि किं वदामि कुत्र गच्छामि इत्येव सः न जानाति एवमेव नवधनजनाः अपि नवधनम् आगतम् इति जनाः अपि धनभ्रमेण किं कुर्वन्ति किमपि किमपि कार्यं कुर्वन्ति अधिक अधिक वस्तूनि अधिकमूल्यवस्तूनि स्वीकुर्वन्ति उत्तम उत्तम अधिक आडम्बरसहित भोजनशालां प्रति गच्छन्ति भोजनं कुर्वन्ति एवं धनव्यय व्ययं कुर्वन्ति किं कारणं नूतनधनम् आगतं तमिळभाषायामपि एका सूक्तिः अस्ति जानन्ति वा एतस्मिन् विषये अल्पत्क पौषु वन्दा अर्धरात्रिल कूड कोडपुडिपा अप्डिन् सोल्वाङ्ग एवं नवधनम् आगतम् इति कारणेन किं करणीयं किं न करणीयम् इत्यपि न जानन्ति ते भ्रान्ताः सन्ति भ्रमसहिताः सन्ति इन्द्रियाणां नियमनं न भवति किं किं न करणीयं किं करणीयम् इत्यपि न जानन्ति ते विनयं त्यक्तवन्तः सन्ति अविनयम् अनुमन्तुं तेषाम् अविनयम् अङ्गीकर्तुं वयं न उत्सहे वयं न इच्छामः अस्माकम् इच्छा नास्ति तेषाम् अविनयकार्यम् अङ्गीकर्तुं वयं न इच्छामः इति दुर्जनानां तादृशदुर्जनानाम् अविनयकार्यम् अङ्गीकर्तुं वयं न इच्छामः न उत्सहे इति सः उत्तमः वदति अतः धनस्य आगमने सत्यपि अस्माभिः उत्तमकार्याणि न त्यक्तव्यानि अधिक आडम्बरसहितकार्याणि न करणीयानि किं किम् आवश्यकम् इन्द्रियाणां नियमनम् इत्यादि
समभावेन भवितव्यम् इति अर्थः अत्र उच्यते. फलमलम् अशनाय स्वादुपानाय तोयम् क्षितिरपि शयनार्थम् वाससे वल्कलम् च नवदन मधुपान भ्रांत सर्वेन्द्रियाणाम् अविनयम् अनुमन्तुम् नोत्सहे दुर्जनानाम्. भगिनी पठतु भगिनी. अस्तु माता. फलमलमशनाय स्वादुपानाय तोयम् क्षितिरपि शयनार्थम् वाससे वल्कलम् च नवदन मधुपान भ्रांत सर्वेन्द्रियाणाम् अविनयम् अनुमन्तुम् नोत्सहे दुर्जनानाम्. फलमलमशनाय स्वादुपानाय तोयम् क्षितिरपि शयनार्थम् वाससे वल्कलम् च नवदन मधुपान भ्रांत सर्वेन्द्रियाणाम् अविनयम् अनुमन्तुम् नोत्सहे दुर्जनानाम्. भोजनार्थम् फलम् पानाय शुद्ध जलम् शयनार्थम् भूमिः वस्त्राय वल्कलम् इति एतदेव जीवनस्य पर्याप्तम्. परम् एतद्विहाय पदवी धनादि गर्वेण इन्द्रिय निग्रहणम् अकृत्वा यः दुष्कर्म करोति तादृशान् दुष्टान् वयं न अङ्गीकुर्मः इति एकः ज्येष्ठः वदति. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांति. धन्यवाद. पुनर्मिलामः. राम राम.